दुर्ज्ञेयां वै दुष्टसम्मर्दिनीं तां दुष्कृत्यादिप्राप्तिनाशां परेशां दुर्गात्राणां दुर्गुणानेकनाशां दुर्गां देवी शरणमहं प्रपद्ये गीर्वाणेशीं गोजयप्राप्तितत्त्वां वेदधारां गीतसारां गिरिस्तां लीलालोलां सर्वगोत्रप्रभुधां दुर्गां देवी शरणमहं प्रपद्ये देवीं दिव्यानन्ददानप्रदानां दिव्यां मूर्तिं धैर्यदां देविकातां देवैर्वन्द्यां दीनदारिद्र्यनाशां दुर्गां देवी शरणमहं प्रपद्ये वीणानादप्रेयसीं वाद्यमुख्यै गीतां वाणिरूपिकां वाङ्मयाख्यां वेदादौतां सर्वदा यं स्तुवन्ति दुर्गां देवी शरणमहं प्रपद्ये शास्त्रारण्ये मुख्यदक्षैर्विवर्ण्यां शिक्षेशानीं शस्त्रविद्याप्रगल्भां सर्वैः शूरैर्नन्दनीयां शरण्यां दुर्गां देवी शरणमहं प्रपद्ये रागप्रज्ञां रागरूपामरागां दीक्षारूपां दक्षिणां दीर्घकेशीं रम्यां हृदि प्राप्यमानां रसज्ञां दुर्गां देवी शरणमहं प्रपद्ये नानारत्नैरुह्यसम्यक् किरीटां निस्त्रैगुण्यां निर्गुणां निर्विकल्पां नीतानन्दां सर्वनादात्मिकां तां दुर्गां देवी शरणमहं प्रपद्ये मन्त्रेशानीं मत्तमादङ्गसंस्थां मादङ्गीमां चण्डमाचामुण्डहस्तां माहेशानीं मङ्गलां वै मनोज्ञां दुर्गां देवी शरणमहं प्रपद्ये हंसात्मानीं हर्षकोटिप्रदानां हा हा हू हू सेवितां हासिनीं तां हिंसाध्वंसां हस्तिनीं व्यक्तरूपां दुर्गां देवी शरणमहं प्रपद्ये प्रज्ञाविज्ञभक्तलोकप्रियैकां प्रातस्मर्यां प्रोलसञ्जप्तमत्मां प्राणदारप्रेरिकां ताप्रसिद्धां दुर्गां देवी शरणमहं प्रपद्ये पद्मकारां पद्मनेत्रां पवित्रां आशापूर्णां पाशहस्तां सुपर्वां पूर्णां पातालादिसंस्थां सुरेज्यां दुर्गां देवी शरणमहं प्रपद्ये यागे मुख्यां देयसम्पत्प्रदात्री मक्रूरां तां क्रूरबुद्धिप्रशानां ध्येयां धर्मां दामिनीं दुस्थितां तां दुर्गां देवी शरणमहं प्रपद्ये